ॐ नमो भगवते वासुदेवाय। सूत उवाच सम्प्रस्थिते द्वारकायां जिष्णौ बन्धुदिदृक्षया ज्ञातुञ्च पुण्यश्लोकस्य कृष्णस्य च विचेष्टितम्। व्यतीताः कतिचिन्मासास्तदा नायात्ततोऽर्जुनः ददर्श घोररूपाणि निमित्तानि कुरोद्वहः। कालस्य च गतिं रौद्रां विपर्यस्तर्तु धर्मिणः पापीयसेन्द्रिणां वार्तां क्रोधलोभानृतात्मनां। जिह्मप्रायं व्यवहृतं शाठ्यमिश्रं च सौहृदं पितृमातृसुहृद्भ्रातृदम्पतीनां च कल्कनम्। निमित्तान्यत्यरिष्टानि काले त्वनुगते नृणां लोभाद्यधर्मप्रकृतिं दृष्ट्वो वाचानुजन् नृपः। युधिष्ठिर उवाच सम्प्रेषितो द्वारकायां जिष्णुर्बन्धुदिदृक्षया ज्ञातुञ्च पुण्यश्लोकस्य कृष्णस्य च विचेष्टितम्। गताः सप्ताधुना मासा भीमसेन तवानुजः नायाति कस्य वा हेतोर्नाहं वेदेदमञ्जसा। अपि देवर्षिणादिष्टः सकालोऽयमुपस्थितः यदात्मनोऽङ्गमाक्रीडं भगवानुत्सिसृक्षति। यस्मान्नः सम्पदो राज्यं दाराः प्राणाः कुलं प्रजाः आसन् सपत्नविजयो लोकाश्च यदनुग्रहात्। पश्योत्पातान्नरव्याघ्रदिव्यान् भौमान् सदैहिकान् दारुणान् शंसतो दूराद्भयन्नो बुद्धिमोहनम्। ऊर्वक्षिबाहवो मह्यं स्फुरन्त्यङ्गपुनः पुनः वेपथुश्चापि हृदये आराद्दास्यन्ति विप्रियम्। शिवैषोऽद्यन्तमादित्यमभिरौत्यनलानना मामङ्गसारमेयोजमभिरेभत्यभेरुवत्। शस्ताः कुर्वन्ति मां सव्यं दक्षिणं पशवो परे वाहांश्च पुरुषव्याघ्रलक्षजे रुदतो मम। मृत्युदूतः कपोतोऽयमुलोकः कम्पयन्मनः प्रत्युलोकश्च कुह्वानैरनिद्रौ शून्यमिच्छतः। धूम्रादिशः परिधयः कम्पते भूः सहाद्रिभिः निर्घातश्च महांस्तातसाकञ्चस्तनजित्नुभिः। वायुर्वातिखरस्पर्शो रजसा विसृजं स्तमः असृग्वर्षन्ति जलदा बीभत्समिव सर्वतः। सूर्यं हतप्रभं पश्य ग्रहमर्दं मिथो दिवि ससङ्कुलैर्भूतगणैर्ज्वलिते इव रोदसी। नद्यो नदाश्चक्षुभिताः सरांसि च मनांसि च न ज्वलत्यग्निराज्येन कालोऽयं किं विधास्यति। न पिबन्ति स्तनं वत्सा न दुह्यन्ति च मातरः रुदन्त्यश्रुमुखा गावो न हृष्यन्त्रिषभाव्रजे। दैवतानि रुदन्तीव स्विद्यन्ति ह्युच्चलन्ति च इमे जनपदाग्रामाः पुरोद्यानाकराश्रमाः। भ्रष्टश्रियो निरानन्दाः किमघं दर्शयन्ति नः मन्य एतैर्महोत्पातैर्नूनं भगवतः पदैः। अनन्यपुरुषश्रीभिर्हीना भोर्हतसौभगा इति चिन्तयतस्तस्य दृष्टारिष्टेन चेतसा राज्ञः प्रत्यागमद्ब्रह्मन् यदुपुर्याः कपिध्वजः। तं पादयोर्निपतितमयथा पूर्वमातुरम् अधोवदनमब्बिन्दोन् सृजन्तं नयनाब्जयोः। विलोक्योद्विग्नहृदयो विच्छायमनुजन् नृपः पृच्छति स्म सुहृन्मध्ये संस्मरन्नारदेरितम्। युधिष्ठिर उवाच कच्चिदानर्तपुर्यान्न स्वजनाः सुखमासते मधुभोजदशार्हार्हसात्वतान्धकवृष्णयः। शूरो मातामहः कच्चित् स्वस्त्यास्ते वाथमारिषः मातुलः सानुजः कच्चित् कुशल्यानकदुन्दुभिः। सप्तस्वसारस्तत्पत्न्यो मातुलान्यः सहात्मजाः आसते सस्नुषाः क्षेमं देवकी प्रमुखा स्वयं। कच्चिद्राजाहुको जीवत्यसत्पुत्रोऽस्य जानुजः
हृदीकः ससुतो क्रूरो जजन्तगदसारणाः आसते कुशलं कच्चिद्ये च शत्रुजिदादयः कच्चिदास्ते सुखं रामो भगवान् सात्वतां प्रभुः प्रद्युम्नः सर्ववृष्णीनां सुखमास्ते महारथः गम्भीररयो निरुद्धो वर्धते भगवानुत सुषेणश्चारुदेष्णश्च साम्बोजाम्बवते सुतः अन्ये च कार्ष्णिप्रवराः सपुत्रा ऋषभादयः तथैवानुचराः शूरे श्रुतदेवोद्धवादयः सुनन्दनन्दशीर्षण्याये चान्ये सात्वतऋषभाः अपि स्वस्त्यासते सर्वे रामकृष्णभुजाश्रयाः अपि स्मरन्ति कुशलमस्माकं बद्धसौहृदाः भगवानपि गोविन्दो ब्रह्मण्यो भक्तवत्सलः कच्चित्पुरे सुधर्मायां सुखमास्ते सुहृद्वृतः मङ्गलाय च लोकानां क्षेमाय च भवाय च आस्ते यदुकुलाम्भोधावाद्योऽनन्तसखः पुमान् यद्बाहुदण्डगुप्तायां स्वपुर्यां यदवोर्चिताः क्रीडन्ति परमानन्दं महापौरुषिका इव यत्पादशुश्रूषणमुख्यकर्मणा सत्यादयोऽद्व्यष्टसहस्रजोषितः निर्जित्य सङ्ख्ये त्रिदशांस्तदाशिषो हरन्ति वज्रायुधवल्लभोचिताः यद्बाहुदण्डाभ्युदयानुजीविनो यदुप्रवीराह्यकुतो भयामुहुः अधिक्रमन्त्यङ्घ्रिभिराहृतां बलात् सभां सुधर्मां सुरसत्तमोचिता कच्चित्ते नामयन्तातभ्रष्टतेजा विभासि मे अलब्धमानो वज्ञातः किं वा तातचिरोषितः कच्चिन्नाभिहतो भावैः शब्दादिभिरमङ्गलैः न दत्तमुक्तमर्थिभ्य आशया यत्प्रतिश्रुतम् कच्चित्त्वं ब्राह्मणं बालङ्गां वृद्धं रोगिणं स्त्रियं शरणोपसृतं सत्त्वं नात्याक्षे शरणप्रदः कच्चित्त्वं नागमो गम्यां वा सत्कृतां स्त्रियं पराजितो वाथ भवान्नोत्तमैर्नासमैः पथि अपि स्वित्पर्यभुङ्क्तास्तं सम्भोज्यान् वृद्धबालकान् जुगुप्सितं कर्म किञ्चित् कृतवान्न यदक्षमम् कच्चित् प्रेष्ठतमेनाथ हृदयेनात्मबन्धुना शून्योऽस्मि रहितो नित्यं मन्यसे तेऽन्यथा नरुक् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे युधिष्ठिरवितर्को नाम चतुर्दशोऽध्यायः सर्वत्र गोविन्दनाम सङ्कीर्तनम् गोविन्द गोविन्द।